श्रीभैरवोवाच देवेशि देहरक्षार्थं कारणं गत्यतां ध्रुवं म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महावायुज्जलेषु च शृङ्गैर्मकरवज्रेषु ज्वरादिव्यादिबहरिषु श्रीदेवी उवाच कथयामि शृणुप्राज्ञा पटो सुकवचं शुभं गोपनीयं प्रयत्नेन मातृचारोपमं यथा तस्य ध्यानं त्रिधा प्रोक्तं सात्विकाधिप्रभेदतः सात्विकं राजसं चैव तामसं देवदर्शनं ध्यानं वन्दे बालं स्फटिकदर्शं कुण्डलोद्भासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्किणीनूपुराद्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां पट्कमनिशं शूलखड्गौ ददानम् उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गरागष्टजं स्मेराश्यं वरदं कपालमभयं शूलं दधानं करैः नीलग्रीवमुदारभूषणशतं शीतां शिशूडोज्ज्वलं बन्धुकारुणवाससं भयहरं देवं सदा भावये ध्याये नीलाद्रिकान्तिं शैशकलधरं मुण्डमालं महेशं दिग्वस्त्रं पिङ्गकेशं ढमरुमतशनं खड्गशूलाभयानि नागं गण्ठां कपालं करसरसिरुहैर्व्रतं हेमदंष्टं सर्पाकल्पं त्रिनेत्रं मणिमयविलसत् किङ्किणीनूपुराध्यम् ॐ श्रीवटुकभैरवकवचस्य महाकालऋषिरनुष्ठच्छन्दः श्रीवटुकभैरवो देवता बम्बेजं ह्रीं शक्तिरापदुद्धारणायेति कीलकं मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः कवचम् ॐ शिरो मे भैरवः पातु ललाटं भीषणस्तथा नेत्रे च भूतहननः सारमय्यानुगो भ्रुवो भूतनाथश्च मे कर्णौ कपोलो प्रेतवाहनः नासापुटौ ततौष्ठौ च भस्माङ्गसर्वभूषणः भीषणास्यो ममास्यं च शक्तिहस्तो गलं मम स्कन्धौ दैत्यैर्विपात बाहुवतुलविक्रमः पाणिकपाणि मे पातु मुण्डमालाधरो हृदं वक्षस्थलं तथा शान्तः कामचारी स्तनं मम उदरं च मे तुष्टक्षेत्रे षट्पार्श्वतस्तथा क्षेत्रपालपृष्ठदेशं क्षेत्राख्योनाभितस्तथा कटिं पापोगनाशश्च वटुकोलिङ्गदेशकं बुधं रक्षाकरः पातु गुरु रक्षाकरः सदा जानु च गुर्गुरारावो जह्ने रक्षतु रक्तपः गुल्फौ च पातु कासिद्धः पादपृष्ठं सुरेश्वरः आपादमस्तकं चैव आपदुद्धारणस्तदा सहस्रारे महापद्मे कर्पूरधवलो गुरु पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मे दिशि रक्षतु सर्वदा आग्नेयां च पातु दक्षिणे छन्दभैरवः नैऋत्यां क्रोधनः पातु मामुन्मत्तस्तु पश्चिमे वायाभ्यां मे कपाली च नित्यं पार्गसुरेश्वरः भीषणो भैरवः पातुत्तरस्यां दिशि सर्वदा संहार भैरवः पातु दिश्यैशान्यां महेश्वरः ऊर्ध्वे पातु विधाता वै पाताले नन्दिको विभुः सद्यज्योतास्तु मां पागात् सर्वतो देवसेवितः अव्वामदेवो पटुप्रीतो रणे घोरे तथा पटु जले तत्पुरुषः पातु स्थले पातु गुरुः सदा डाकिनीपुत्रकः पातु तारांष्टलाकिनीसुतः पातु साकलतो भ्रातृं श्रियं मे ततं गिरः लाकिनीपुत्रकः पातु पशूनश्वाणचं सदा महाकालो पटुच्छात्रं सैन्यं वैकालभैरवः राज्यं राजश्रियं पागात् भैरवो भीतिहारकः रक्षाहीनं तु यस्थानं वर्जितं कवचेन च तत्सर्वं रक्ष मे देव त्वं यथा सर्वरक्षकः ये तत्कवचमीशानत्तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं सृष्ट्रियं यस्मै कस्मै न दातव्यं कवचेशं सुदुर्लभं न देहं वरशिष्येभ्यः कृपणेभ्यश्च शङ्कर यो ददाति निषिद्धेभ्यो स वै भ्रष्टो भवेत् ध्रुवम् अनेन कवचेशेन रक्षां कृत्वा ध्वजोत्तमः विचरन्यत्र कुत्रापि विघ्नौघै प्राप्यतेन सह मन्त्रेण म्रियते योगी कवचं यन्न रक्षितः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसां भूर्चेरम्भात्वचेवापि लिखित्वा विधिवत् प्रभो धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति प्रभावं वै कवचस्यास्य वर्णितं नमो भैरवदेवाय सारभूताय वै नमः नमस्त्रैलोकनाथाय नाथनाथाय वै नमः इति श्रीविश्वशारोद्धारतन्त्रे आपदुद्धारकल्पे भैरवभैरवीसंवादे वटुकभैरवकवचं समाप्तम्।